द्वितीयोऽध्यायः दिनचर्या अध्याय। अथातो दिनचर्या अध्यायं व्याख्यास्यामः। इतिहस्माहुर आत्रेयादयो महर्षयः। ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निरवर्त्य कृतशौचविधिस्ततः। अर्कण्योग्रधखदीरकरञ्जककुभादिजं प्रातभुक्त्वा च मृद्वग्रं कषायकटुतिक्तकं कनिन्यग्रसमौस्थोलं प्रागृह्णं द्वादशाङ्गुलं भक्षयेदन्तपवनं दन्तमांसान्यबाधयन्। नाद्यादजीर्णवमथु श्वासकाशज्वरार्दिति तृष्णास्य पाकहृन्नेत्र क्षीरः कर्णामयी च तत्। सौवीरमञ्जनं नित्यं हीतं मक्ष्णोस्ततो भजेत्। चक्षुस्तेजोमयं तस्य विशेषात् क्लेश्मतो भयम्। योजये सप्तरात्रे अस्मात् स्रावनार्थं रसाञ्जनं ततो नावनगण्डूष धूमताम्बूलभाग् भवेत्। ताम्बूलं क्षतपित्तास्त्र रुक्षोत्कुपितचक्षुषां विषमूर्च्छामदार्तानां पथ्यं शोषिणामपि। अभ्यङ्गमाचरे नित्यं स जराश्रमवातः दृष्टिप्रसादपृष्ट्यायुः स्वप्नसुत्वक्त्वद्राढ्यकृत्। शिरः श्रवणपादेषु त्वं विशेषेण शीलयेत्। वर्जोऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्यजीर्णिभिः। शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः। तृष्णाक्षयः प्रतमको रक्तपित्तं श्रमः क्लमः अतिव्यायामतः कासो ज्वरश्छर्दिश्च जायते। व्यायामजागराध्वस्त्री हास्यभाष्यादिसाहसं गजं सिंहम् इवाकर्षन् भजनन्ती विनश्यति। उद्वर्तनं कफहरं मेधसः प्रविलायनं स्थिरीकरणमङ्गानां त्वक्प्रसादकरं परम्। दीपनं वृषमायुष्यं स्नानमूर्जाबलप्रदं कण्डूमलश्रमस्वेद तन्द्राचूडदाहपाम्पजीत्। उष्णाम्बुनाथस्य कायस्य परिषेको बलावहः तेनैव तुत्तमाङ्गस्य बलहृतेश चक्षुषाम्। स्नानमधिर्तनेत्रास्य कर्णरोगातिसारिषु आध्यानपीनसाजीर्णभुक्तवत्सु च गहीर्तं। जीर्णे हितं मीतं चाद्यानवेगानिरयेद्बलात् न वेगितोऽन्यकार्यः स्यान्नाजित्वा साध्यमामयम्। सुखार्ता सर्वभूतानां मताः सर्वाः प्रवृत्तयः। सुखं च विना धर्मात् तस्माद्धर्मं परो भवेत्। भक्त्या कल्याणमित्राणि सेवेततरदूरगः हिंसात्सेयान्यथा कामं पैशून्यं परुषान्नृते। सम्भिनालापं व्यापादम् अभिध्यां दृग्विपर्ययं पापं कर्मेऽपि दशधा कायवाङ्मानसैत्यजेत्। थैंक यू।